नमस्काराः सुधीयः सिद्धान्तकौमुद्याः भुवादिप्रकरणपाठे भवतां समेषां स्वागतम् अस्ति। अद्य 200तमः पाठः प्रारभ्यते। विगते पाठे गुपधातोः गुपेर्निन्दायाम् इति वार्तिकेन निन्दायाम् अर्थे गुप्तिस्किद्भ्यः सन् इति सन् प्रत्यये कृते जुगुप्स इति सन्नन्त धातु रूपं साधयित्वा तस्य सन्नन्तस्य धातोः सर्वेषु लकारेषु रूपाणि निगदितानि। अत्र गुपादीनां धातूनां विषये स्पष्टतायै काश्चन पंक्तयः सन्ति ग्रन्थे। ताः पंक्तयः व्याख्यातव्याः। तथा ही पंक्तिरस्ति गुपि प्रभृतयः कितभिन्ना निन्दाद्यर्थका एवानुदात्तेतः। उक्तं पूर्वम् अथ अष्टौ अनुदात्तेतः। अष्टौ धातवः अनुदात्तेतः सन्ति, अनुदात्तानुबन्धकाः सन्ति। तेषु गुप गोपने तिज निशाने मान पूजायां बध बंधने इति चत्वारः धातवः उक्ताः। तत्र उच्यते गुपि प्रभृतयः ये चत्वारः धातवः सन्ति ते अनुदात्तेतः सन्ति इति उक्तं प्राक्। परन्तु अत्र विशेषेण ज्ञातव्यं यद् एते अनुदात्तेतः तदैव भवन्ति यदा निन्दाद्यर्थकाः भवन्ति। अर्थात् यस्मिन् अर्थे निन्दादौ सन् प्रत्ययो विहितः तस्मिन्नेव अर्थे इमे धातवः अनुदात्तेतः सन्ति, नान्यस्मिन् अर्थे। यथा धातु पाठे गुप गोपने इति उक्तं, गोपनं रक्षणं। रक्षणे अर्थे गुप धातुः अनुदात्तेत नास्ति। तर्हि कुत्रार्थे वर्तते? गुपेर्निन्दायाम् इति वार्तिकेन निन्दायाम् अर्थे वर्तमानात् गुप धातोः गुप्तिस्किद्भ्यः सन् इति सूत्रेण सन् प्रत्ययो विधीयते। यस्मिन् अर्थे सन् प्रत्ययो विधीयते तस्मिन्नेव अर्थे गुप धातुः अनुदात्तेत वर्तते। यद्यपि गुप्तिस्किद्भ्यः सन् इति सूत्रेण त्रिभ्यः धातुभ्यः सन् विहितः अस्ति, तथा मान बध दान शान्भ्यो दीर्घश्चाभ्यासस्य इति सूत्रेण चतुर्भ्यः धातुभ्यः सन् विधीयते। तथापि अत्र गुपि प्रभृतयः इति कथनेन एते चत्वारः एव धातवः ग्राह्याः। गुप गोपने तिज निशाने मान पूजायां बद बंधने। न तु कित। कित धातुः अग्रे वक्ष्यते कित निवासे इति। सः अनुदात्तेत नास्ति धातु पाठे। सः परस्मैपदिषु धातुषु पठितः, अतः सः उदात्तेत वर्तते। अतः तस्य ग्रहणं अत्र गुपि प्रभृतयः इति पदेन न कर्तव्यम्।
एवमेव दानशानौ धातु अग्रे स्वरितेत्सु धातुषु पठिष्येते। तौ अपि अनुदात्ते तौ न स्तः। अतः तयोरपि ग्रहणम् अत्र गुपि प्रभृतयः इति पदेन न कार्यम्, किन्तु चतुर्णां धातूनां ग्रहणम्। ये धातवः अत्र उक्ताः गुप गोपने तिज निशाने मान पूजायां बध बंधने, एते चत्वारः धातवः अनुदात्तेतः सन्ति इति उक्तम्, परन्तु इदं ज्ञातव्यं यत् एते तस्मिन्नेव अर्थे अनुदात्तेतः सन्ति यस्मिन् यस्मिन् अर्थे यस्मात् यस्मात् धातोः सन विधीयते। यथा निंदायाम अर्थे गुपेः सन विधीयते, अतः गुप धातुः निंदायाम एव अर्थे अनुदात्तेत्। क्षमायाम अर्थे तिज धातोः सन विधीयते, अतः क्षमायाम एव अर्थे तिज धातुः अनुदात्तेत्। तथैव मानेर जिज्ञासायाम इति वार्तिकेन जिज्ञासायाम अर्थे जिज्ञासा प्रयोज्ये विचारे अर्थे मान धातोः सन विधीयते, अतः मान धातुः जिज्ञासायाम एव अर्थे अनुदात्तेत्। तथैव बधेश्चित्त विकारे इति वार्तिकेन चित्त विकारे अर्थे बध धातोः सन विधीयते, अतः बध धातुरपि चित्त विकारे एव अर्थे अनुदात्तेत वर्तते। नान्येषु अर्थेषु ते अर्थाः धातुपाठे पठिताः वा स्युः अथवा धातूनाम् अनेकार्थत्वात् ते अन्ये अन्ये वा स्युः, तेषु तेषु अर्थेषु एते धातवः अनुदात्तेतः न सन्ति इति स्पष्टीक्रियते। गुपि प्रभृतयः कित भिन्नाः, कित धातोः अपि सन विहितः, परन्तु कित धातुः अनुदात्तेत् नास्त्येव, सः परस्मैपदीषु उदात्तेत्सु पठितः वर्तते, अतः कित भिन्नाः इत्युक्तम्। दानशानौ च स्वरितेतौ, अग्रे पठिष्यमाणौ दानशानौ धातु अपि अनुदात्तेतौ न स्तः, अपितु ते स्वरितेतौ पठितौ स्तः। अतः तद्विषयेपि इदं वाक्यं न प्रभवति। एते नित्यसन्नन्ताः, एते धातवः यस्मात् धातोः यस्मिन् अर्थे सन् प्रत्ययः विहितः सः सन् नित्यमेव भवति, अर्थात् तस्मिन् अर्थे सन्नन्तः एव धातुः प्रयुज्यते, न तु केवलः। यथा गुप धातोः निंदायाम अर्थे सन् विहितः, अस्य अयम् अभिप्रायः यत् निंदायाम अर्थे सन्नन्तः एव गुप धातुः प्रयुज्यते, जुगुप्सते इत्येव प्रयोगो भवति। केवलस्य गुप धातोः निंदायाम अर्थे प्रयोगो नास्ति। एवमेव क्षमायाम अर्थे तिज धातोः सन् प्रत्ययो विहितः, सः नित्यम् अस्ति, अर्थात् सन्नन्तः एव। तितिक्ष इति धातुः क्षमायाम अर्थे प्रयुज्यते, तितिक्षते इति। क्षमायाम अर्थे केवलस्य तिजेः प्रयोगो नास्ति। तथैव मानेर जिज्ञासायाम इति वार्तिकेन जिज्ञासायाम अर्थे मान धातोः सन् विहितः, तस्य अयम् अर्थः यत् जिज्ञासायाम अर्थे मान धातुः सन्नन्तः एव प्रयुज्यते, न तु सनं विना तस्य प्रयोगो भवति। तेन जिज्ञासायाम अर्थे कः प्रयोगो भवति? मीमांसते। एवमेव चित्त विकारे अर्थे बधेः धातोः सन् विहितः, तेन सन्नन्तः एव धातुः बध धातुः चित्त विकारे प्रयुज्यते, बीभत्सते इत्येव प्रयोगो भवति। सनं विना
एतेषु अर्थेषु एतेषां धातूनां प्रयोगो नास्ति। अतः उक्तम एते नित्यसन्नन्ताः। अर्थान्तरे तु अननुबन्धकाश्चुरादयः। इयं तु कथा जाता यस्मिन् यस्मिन् अर्थे यस्मात् यस्मात् धातोः सन् विहितः तस्मिन् तस्मिन् अर्थे एते धातवः अनुदात्तेतः सन्ति, अन्यस्मिन् अर्थे अनुदात्तेतः न सन्ति, किंच तस्मिन् तस्मिन् अर्थे एते धातवः नित्यं सन्नन्ताः एव सन्ति, सनं विना एतेषां धातूनां प्रयोगो न भवति। किन्तु यदि भिन्नाः अर्थाः स्युः एतेषां धातूनां, गुप धातोः निन्दातिरिक्तः अर्थः स्यात्, तिज धातोः क्षमातिरिक्तः अर्थः स्यात्, मान धातोः जिज्ञासातिरिक्तः अर्थः स्यात्, बध धातोः चित्र विकारातिरिक्तः अर्थः यदि स्यात् तर्हि किं भवेत्? तर्हि कस्य धातोः प्रयोगो भवेत्? किम् एतेषां धातूनां केवलानां प्रयोगो भवति अथवा तत्रापि किमपि वक्तव्यमस्ति? तत्रापि एते अनुदात्तेतः सन्ति अथवा न सन्ति इति जिज्ञासा इदानीम् अवशिष्यते। अस्याः जिज्ञासायाः समाधानाय उच्यते आचार्यैः अर्थान्तरे तु अननुबन्धकाश्चुरादयः। एते धातवः अर्थान्तरेषु अन्येषु अर्थेषु अर्थात यस्मिन् अर्थे सन् विहितः तम अर्थं विहाय अन्यस्मिन् अन्यस्मिन् अर्थे एते धातवः अनुदात्ताः अनुदात्तेतः नैव सन्ति। तर्हि यदि अनुदात्तेतः न सन्ति तर्हि कः अनुबन्धः तत्र? उच्यते अननुबन्धकाः एव सन्ति। गुपादिषु धातुषु निन्दाद्यतिरिक्तेषु अर्थेषु कश्चन अनुबन्ध एव नास्ति, निरनुबन्धकाः एव एते भवन्ति। अनुबन्धं विनैव उपदिश्यन्ते, स उपदेशोऽपि भुवादौ न। एते धातवः निन्दादि भिन्नेषु अर्थेषु भौवादिकाः न भवन्ति, तर्हि उच्यते चुरादयः। अननुबन्धकाश्चुरादयः सन्ति। चुरादिगणे एतेषां धातूनां पाठो मन्तव्यः। चुरादिगणे चुरादिभ्यो णिच् इति नित्यं स्वार्थिकः णिच् प्रत्ययो भवति। अतः स्वार्थिक नियन्ताः भवन्ति अन्येषु अर्थेषु। गुपधातुः निन्दातिरिक्तेषु अर्थेषु स्वार्थिक नियन्तः, तिज धातुः क्षमातिरिक्तेषु अर्थेषु स्वार्थिक नियन्तः, एवमेव मान धातुः जिज्ञासातिरिक्तेषु अर्थेषु स्वार्थिक नियन्तः, बध धातुश्चापि चित्तविकारातिरिक्तेषु अर्थेषु स्वार्थिक नियन्तः अस्ति। तत्र चुरादौ एतेषां धातूनां कश्चन अनुबन्धो न भवति। चुरादौ स्वार्थे नित्यं णिच् भवति, अणिजन्ताच्च धातोः उभयम् अपि पदं प्रयुज्यते, परस्मैपदम् अपि आत्मनेपदम् अपि। यथा स्वरितेतः धातोः नीतश्च धातोः उभयं पदं भवति, तथैव णिचश्च इति सूत्रेण णिजन्तात् धातोः कर्तृगामिनी क्रियाफले आत्मनेपदम् अन्यथा परस्मैपदं भवति। एवं उभे अपि पदे भवतः। अतः तत्र अनुबन्धस्य कस्यचन आवश्यकता नास्ति। यदि तत्रापि अनुबन्धकरणं स्यात् तर्हि अनिष्टापत्तिः स्यात्। का अनिष्टापत्तिः स्यात् इति अग्रे वक्ष्यते। अतः उक्तम् अर्थान्तरे तु अननुबन्धकाश्चुरादयः। अर्थान्तरे अर्थात् निन्दादि भिन्नेषु अर्थेषु एते धातवः गुपादयः अननुबन्धकाः सन्ति, अनुबन्धविरहिताः सन्ति, किंच
भौवादिकाः न सन्ति अपितु चौरादिकाः सन्ति। चुरादिगण पठितत्वात् नित्यं स्वार्थे णिचं लभन्ते, अतः णिजन्तस्य प्रयोगो भवति। एवं एतावता कथनेन किं सिद्धं, किम अवगतम् अस्माभिः, यत् गुपादीनां धातूनां केवलानां प्रयोगो न भवति। निन्दादिषु अर्थेषु सन्नन्तस्य प्रयोगो भवति, निन्दातिरिक्तेषु अर्थेषु ण्यन्तस्य चुरादिगण पाठात् कारणात् ण्यन्तस्य प्रयोगो भवति, केवलस्य प्रयोगो नास्त्येव। तर्हि प्रश्नः उदेति, यदि गुपादीनां केवलानां प्रयोग एव नास्ति, निन्दादौ अर्थे सन्नन्तस्य भिन्नेषु अर्थेषु णिजन्तस्य प्रयोगो भवति, तर्हि एतेषां धातूनां अनुदात्तत्वकरणं किमर्थम्? एते धातवः अनुदात्तेतः पठिताः, तस्य अनुदात्तत्वपाठस्य फलं किम्? किमपि फलं न दृश्यते। तर्हि किमर्थम् एते अनुदात्तेतः पठिताः इति प्रश्नो भवेत्। तस्य प्रश्नस्यापि उत्तरं दीयते अनुबन्धस्य केवले अचरितार्थत्वात् सन्नन्तात्तन्। अनुदात्तकरणं किमर्थम् इत्युच्यते सन्नन्तात् तङर्थम्। यतो हि केवलानां गुपादीनां प्रयोगो न भवति कस्मिंश्चिदपि अर्थे, निन्दादौ सन्नन्तस्य प्रयोगो भवति, अन्येषु अर्थेषु ण्यन्तस्य प्रयोगो भवति। तर्हि केवलानां धातूनां यत् अनुदात्तत्वकरणं तत्तु अचरितार्थं संजातं, निष्फलं संजातं, केवलानां प्रयोग एव नास्ति यदा, तदा एते अनुदात्तेतः किमर्थं पठिताः? अनुदात्तेत्वस्य फलं किम्? किमपि फलं नैव दृश्यते। अतः अनुदात्तत्वकरणम् अचरितार्थं संजातं। परन्तु शास्त्रेऽस्मिन् किमपि अनर्थकं नास्ति। अतः एतेषाम् अनुदात्तत्व पाठ सामर्थ्यात् किं भवति? सन्नन्तात् धातोः आत्मनेपदं भवति। सन्नन्तात् धातोः आत्मनेपदं विधाय एतेषाम् अनुदात्तत्वकरणं सार्थकं जायते, निरर्थकता नास्ति। अतः उच्यते अनुबन्धस्य केवले अचरितार्थत्वात्। केवलस्य धातोः प्रयोगाभावात् तत्र केवले अनुदात्तत्वकरणस्य अचरितार्थत्वात् निष्फलत्वात् तेन अनुदात्तत्वकरणेन किं भवति? उच्यते सन्नन्तात् धातोः तङ् आत्मनेपदं भवति। अनुदात्तत्वकरण साफल्यम् अपि संजातम्। धातोः इति अविहितत्वात् धातोरित्यविहितत्वात् सनोत्र नार्धधातुकत्वं तेन इट् गुणौ न। इदानीं प्रश्नः आयाति, गुप् धातोः सन्नन्तस्य किं रूपं साधितम् अस्माभिः? जुगुप्स इति। तस्मात् लटि जुगुप्सते इत्यादीनि रूपाणि एवं अन्येष्वपि लकारेषु तानि तानि रूपाणि निगदितानि। परन्तु प्रश्नः अयमस्ति, यद् सन् प्रत्ययः तिंशिद् भिन्नः प्रत्ययो विद्यते, तिंशिद् भिन्नानां धातोर्विहितानां प्रत्ययानां का संज्ञा भवति? आर्धधातुकं शेषः इत्यनेन आर्धधातुक संज्ञा भवति। तिंशिद् भिन्नत्वात् सन् प्रत्ययः आर्धधातुक संज्ञकः अस्ति। तस्मिन् आर्धधातुके प्रत्यये परे गुप् धातौ उपधाभूतः यः उकारः, तस्य उकारस्य पुगन्तलघुपधस्य च इति गुणेन भाव्यम्।
उकारस्य गुणः स्यात् ओकारः। किंच सन प्रत्ययः सकारादिः अस्ति, सकारः वल् वर्तते, अतः वलादिरयं प्रत्ययः। तो वलाद्यार्धातुकत्वात् गुप धातोः अनिट्कत्वाभावात्, गुप धातुः अनिट् नास्ति, सेट् वर्तते, अनिट्कारिकासु अस्य पाठो नास्ति, अतः सनः इडागमेन भाव्यम्। कार्यद्वयम् इष्टं, किम्? एकं सनः इडागमः, अपरं च धातोः पुगन्तलघुपद गुणः। तो एते द्वे अपि कार्ये कथं न क्रियते? गुणं विनैव इडागमं विनैव रूपं साधितं जुगुप्सते इति तत् कथम्? अस्य प्रश्नस्य समाधानं कृतम् आचार्येण धातुः इति अविहितत्वात् सनोत्र नार्थधातुकत्वम्। अत्र गुप्तिस्किद्भ्यः सन इति सूत्रेण विहितः मान बध दान शान्भ्यो दीर्घश्चाभ्यासस्य इति सूत्रेण च विहितः यह सन प्रत्ययः स वस्तुतः आर्धधातुक संज्ञको नास्ति। कुतो नास्ति? तो यतो हि आर्धधातुकं शेषः इति सूत्र व्याख्याने वृत्तौ स्पष्टतया उक्तम् एव अस्ति। किम्? तिंशिद्भ्यः अन्यः धातोरिति विहितः प्रत्ययः आर्धधातुक संज्ञकः स्यात्। तिंशिद् भिन्नत्व मात्रेण आर्धधातुक संज्ञा न भवति, किन्तु तिंशिद् भिन्नानां तेषां प्रत्ययानाम् आर्धधातुक संज्ञा भवति ये प्रत्ययाः धातोः इत्यधिकृत्य विहिताः स्युः। यथा धातोः कर्मणः समान कर्तृकादिच्छायां वा इति सूत्रेण यह सन प्रत्ययो विधीयते सह धातोः इत्युच्चार्य विधीयते। अतः तस्य सन प्रत्ययस्य धातोः इत्युच्चार्य विहितत्वात् भवति आर्धधातुक संज्ञा। किन्तु अत्र गुप्तिस्किद्भ्यः सन इति सूत्रे धातोः इति पदस्य उच्चारणं नास्ति, एवमेव मानबध इति सूत्रेपि नास्ति। धातोः इति अनुच्चार्यैव सन प्रत्यय विधानात् अस्य सनः आर्धधातुक संज्ञा न भवति। आर्धधातुकत्वाभावात् इडागमस्य प्रसंगोऽपि नास्ति, किंच गुणस्यापि प्रसंगो नास्ति। अतः गुप धातुर्गुणोऽपि न प्रवर्तते, किंच सनः इडागमोऽपि न प्रवर्तते। अतः गुप धातोः सनि संज्ञोः इति धातोर्द्वित्वे अभ्यास कार्ये जुगुप्स इति सन्नन्तो धातुर्जायते, तस्य सनाद्यन्ता धातवः इति धातु संज्ञा भवति। तस्मात् धातोः लडादिषु लकारेषु जुगुप्सते इत्यादीनि रूपाणि सिद्ध्यन्ति, तानि रूपाणि निगदितानि एव। अतएव उक्तं तेन इड् गुणौ न, तेन सनः अस्य सनः आर्धधातुक संज्ञायाः अभावेन इड् गुणौ न भवतः। न सनः इडागमो भवति नापि धातुर्गुणो भवति। अतः जुगुप्सते इति लटि रूपं, जुगुप्साञ्चक्रे इति लिटि रूपम्। अन्येष्वपि लकारेषु सर्वाणि रूपाणि विगते पाठे एव यह एव अस्माभिः उक्तानि। एवं तिज धातोः सन प्रत्ययो भवति क्षमायाम् अर्थे। तिज धातोः सनि सन्नन्तस्य संज्ञोः इति द्वित्वे तेज तेज स पूर्वस्य अभ्यास संज्ञायाम् अभ्यास कार्ये हलादिशेषे ति तिज स जकारस्य कुहोश्चु इति चुत्वे गकारे गकारस्य खरिच इति चर्त्वे ककारे ककारात् परस्य सनः सकारस्य आदेश प्रत्ययोः इति मूर्धन्यादेशे क श वर्णयोर्योगे क्ष इति रूपे तितिक्ष इति धातुः जायते।
तस्य तितिक्ष धातोः रूपाणि लटि तितिक्षते, लिटि तितिक्षां चक्रे, तितिक्षामाश तितिक्षां बभूव, लुटि तितिक्षिता, लिटि तितिक्षिष्यते, लोटि तितिक्षतां, लङि अतितिक्षत, विधिलिंगी तितिक्षेत, आशीर्लिंगी तितिक्षिशिष्ट, लुङि अतितिक्षिष्ट, दृङि अतितिक्षिष्यत। एवं मान धातोः शनि प्रत्यये धातोर्द्वित्वे संज्ञो इति मान मान स पूर्वस्य अभ्यास संज्ञायाम अभ्यास कार्ये हलादिशेषे मा मान स अभ्यासे आकारस्य ह्रस्व इति ह्रस्वे म मान स संज्ञतः इति अकारस्य इकारादेशे मी मान स मान बददान शानभ्यो दीर्घश्चाभ्यासस्य इति अभ्यासे कारस्य दीर्घादेशे मीमांस नकारस्य नश्चापदान्तस्य झलि इति अनुस्वारादेशे मीमांस इति धातुः जायते। तस्य रूपाणि लटि मीमांसते, लिटि मीमांसां चक्रे, मीमांसां बभूव, मीमांसा मास, लुटि मीमांसिता, लिटि मीमांसिष्यते, लोटि मीमांसतां, लङि अमीमांसत, विधिलिंगी मीमांसेत, आशीर्लिंगी मीमांसिशिष्ट, लुङि अमीमांसिष्ट, लृङि अमीमांसिष्यत। अग्रे उक्तम मीमांसते इति रूपम् उक्त्वा अग्रे उक्तम भषभावः चर्त्वं बिभत्सते। बध धातोः बधेश्चित्त विकारे, चित्त विकारे अर्थे वर्तमानात् बध धातोः सन भवति। शनि संज्ञो इति धातोर्द्वित्वं भवति। धातोर्द्वित्वे कृते बध बध स पूर्वस्य अभ्यास संज्ञायाम हलादिशेषे ब बध स अभ्यासे अकारस्य संज्ञतः इति इत्वे मान बध दान शानभ्यो दीर्घश्चाभ्यासस्य इति इकारस्य दीर्घादेशे बि बध स बध इत्यस्य एकाचो बशो भष जशन्तस्य धो इति बशः बकारस्य भष भावेन भकारादेशः बि भद स धकारस्य चर्त्वेन तकारः बिभत्स इति धातुरूपं जातं सन्नन्तं। तस्मात् रूपाणि लटि बिभत्सते, लिटि बिभत्सां चक्रे, बिभत्सां बभूव, बिभत्सा मास, लुटि बिभत्सिता, लिटि बिभत्सिष्यते, लोटि बिभत्सतां, लङि अबिभत्सत, विधिलिंगी बिभत्सेत, आशीर्लिंगी बिभत्सिशिष्ट, लुङि अबिभत्सिष्ट, लृङि अबिभत्सिष्यत। एवं च एतेषां चतुर्णां धातूनां सर्वाणि रूपाणि उक्तानि। अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति शान्ति।